Hare Krishna, everyone. Today on this auspicious Ekadashi day, we are starting with the Bhagavad Gita recitation. I welcome you all. I welcome all the devotees. All glories to Sri Prabhupada. All glories to Jai Pataka Swami Prabhuji. All glories to our founder Namanishta Prabhuji, and all glories to our devotees who are devotees also. And we'll start with Mangala Charan. Mataji will be starting with Mangala Charan, I think. Okay, Chitra, Mataji. yeah, you can carry on, Mataji. Hare Krishna. Om Shri Paramatmani Namaha. Om Ajnanatimirandasya Jnananjanashalakaya Chakshurunmilitam Yena Tasmai Shri Gurave Namaha. Shri Chaitanya Manobishtam Stapitam Yena Bhutale Swayam Rupa Kadhamayam Dadati Swapadantikam Vandeham Shri Guru Shri Yutapada Kamalam Shri Guru वैष्णवांश्च श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्य देवं श्री राधा कृष्ण पादान् सहगण ललिता श्री विशाखान्वितांश्च हे कृष्ण करुणा सिन्धो दीनबन्धो जगत्पते गोपेश गोपिका कान्त राधा कान्त नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्य एव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमो ओं विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन् इति नामिने नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेषा शून्यवादी पाश्चात्य देशतारिणे जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधार श्रीवासादि गौर भक्त वृंद हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण। Now we'll do Gita Mahatmya. Gita Mahatmya written by Sri Adi Shankaracharya. All glories to our Guru Srila Prabhupada, to our Guru Maharaj, who is Sri Jai Pataka Swami Maharaj, and our temple president, His Grace Ramanishta Das Prabhuji. Hare Krishna. Gita Shastram Idham Punyam Yapate Prayata Puman Vishnu Padam Avapnoti Bhaya Shokadi Varjitaha. One who with a regulated mind recites with devotion the Bhagavad Gita scripture, which is the bestower of all virtue, will attain the holy abode such as Vaikuntha, the residence of Lord Vishnu, which is always free from materialistic qualities based on fear and lust. गीता ध्याननशीलस्य प्राणायामपरस्य च one नैव सन्ति हि पापानि पूर्वजन्मकृतानि च. If one reads Bhagavad Gita very sincerely and with all seriousness, then by the grace of the Lord, the reactions of his past misdeeds will not act upon him. मलिने मोचनं पुंसां जलस्नानं दिने दिने सकृत् गीतामृतस्नानं संसारमलनाशनम्. One may cleanse himself daily by taking a bath in water, but if one takes a bath even once in the sacred Ganges water of Bhagavad Gita, for him the dirt of the material life is altogether vanquished. गीता सुगीत कर्तव्य किं मन्ये शस्त्र विस्तरैः
ya swayam padmanabhasya mukha padmad vinishrita. Because Bhagavad Gita is spoken by the Supreme Personality of Godhead, one need not read any other Vedic literature. One need only attentively and regularly hear and read Bhagavad Gita. In the present age, people are so absorbed in mundane activities that it's not possible for them to read all the Vedic literatures. But this is not necessary. This one book, Bhagavad Gita, will suffice because it is the essence of all Vedic literature, and especially it is spoken by the Supreme Personality of Godhead. Bharatamrita sarvasvam Vishnu Vaktrad Vinishritam Gita Gangodakam Pitva Punarjanmana Vidyate. By drinking the Ganges water of the Gita, the divine quintessence of the Mahabharata, emanating from the holy lotus mouth of the Lord Vishnu, one will never take rebirth in this material world again. In other words, by devotionally reciting the Gita, the cycle of birth and death is terminated. सर्वोपनिषदो गावो दुग्धगोपालनन्दनः पातो वत्ससुधीर्भोक्ता दुग्धं गीतामृतं महत्. All the Upanishads are like cow, and the milker of the cow is Lord Shri Krishna, the son of Nanda. Arjuna is the calf, the beautiful nectar of the Gita is the milk, and the fortunate devotee of the fine theistic intellect are the drinkers and enjoyers of this milk. एकं शास्त्रं देवकी पुत्र गीतम् एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्माप्येकं तस्य देवस्य सेव. There need be only one holy scripture, the divine Gita, sung by Lord Shri Krishna. Only one worshipable Lord, Lord Shri Krishna. Only one mantra, his holy names, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. And only one duty, devotional service unto that supreme worshipable Lord, Shri Krishna. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, everyone. Hare Krishna Mataji, Dandavat Pranam. Very nice Mataji. Hare Krishna Mataji, Dandavat Pranam. Hare Krishna, we can start. Hare Krishna. Hare Krishna. Hare Krishna Mataji. Hare Krishna. Okay, the first chapter, Akinapelli. Yes. Hare Krishna Mataji. Yeah, you can start. I think Mataji is carrying the weight, Mataji. Yeah, okay, start. Om Shri Paramatmane Namaha. Athah Prathamodhyayah. Arjuna Vishada Yogaha. Dhritarashtra Uvacha. Dharma Kshetre Kurukshetre. Samaveta Mamakah Pandavaschaiva Kimakurvata Sanjaya. Sanjaya Uvacha Drishtva tu Pandavanikam Vyudham Duryodhanastada Acharyamupasanghamya Rajavachanam Abravit Pasyaitam Panduputranam Acharya Mahatim Chamum Vyudham Drupada Putrena Tavasishyena Dhimata Atra Shura Maheshwasaah Bhimarjuna Samayudhi Yuyudhano Viratascha Drupadascha Maharatha Drishtaketuschekitanaha Kashirajascha Viryavan Purujit Kunti Bhojascha Shaibhyascha Narapungavaha Yudha Manyuscha Vikrantaha Uttamaujaश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तम नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः
मदर्थे त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितम् पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयन् हर्षं कुरुवृद्धः पितामहः सिंहनादं विनद्योच्छैः शङ्खं दद्मौ प्रतापवान् ततः शङ्खाश्च भैर्यश्च पणवानकगोमुखाः सहसैवाभ्यहन्यन्त सशब्दस्तु मुलोऽभवत् ततः श्वेतैर्हयैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतुः पाञ्चजन्यं हृषीकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मावृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सह देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खान् दद्मुः पृथक् पृथक् सघोषोधार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथः व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः हृषीकेशं तदा वाक्यम् इदमाह महीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापयमेच्युत यावदेतान्निरीक्षेऽहम् योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानानवेक्षेऽहम् य एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धेर् युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो हृषीकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् समवेतान् कुरूनिति तत्रापश्यत् स्थितान् पार्थः पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदुश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेमं स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपथुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रंसते हस्तात् त्वच्चैव परिदह्यते न च शक्नोम्यवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि
विपरीतानि केशव न च श्रेयोनुपश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नो राज्यं भोगाः सुखानि च तैमेव स्थिता युद्धे प्राणां त्यक्त्वा धनानि च आचार्याः पितरः पुत्राः तथैव च पितामहाः मातुलाः श्वशुराः पौत्राः श्यालाः सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतोः किन्नु मही कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्याज्जनार्दन पापमेवाश्रयेदस्मान् हत्वैतान् आततायिनः तस्मान्नार्हा वयं हन्तुम् धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथं न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुम् कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलं कृत्स्नम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेया जायते वर्णसङ्करः संकरो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो ह्येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानां वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासः भवतीत्यनुशुश्रुमा अहो बत महत्पापम् कर्तुं व्यवसिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुद्यताः यदि मामप्रतीकारम् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युः तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य शशरं चापं शोकसंविघ्नमानसः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। हरे कृष्ण Hare Krishna, Hare Krishna, हरे राम हरे राम हरे हरे Hare Krishna, Hare Krishna, Krishna हरे राम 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 हरे हरे Hare Krishna, Krishna Krishna, Hare Hare, Hare Ram, Hare Ram. हरे कृष्णा।
Hare Krishna. Hare Krishna. Who's taking chapter 2 for 1 to this? I'm not able to see. Can you? It's Manisha Anu. Not Yes, able to Manisha. see her. Hare Krishna Mataji. Okay. Mataji, you are joined? Yes, join. Yeah, okay. Start, Hare Mataji. Krishna. द्वितीयोऽध्यायः साङ्ख्ययोगः. ॐ श्री परमात्मने नमः. हरे कृष्ण. सञ्जय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यमुवाच मधुसूदन. श्रीभगवानुवाच उदस्त्वाकश्मलमितं विषमे समुपस्थितम् अनार्यजुष्टमसौर्ग्यमकीर्तिकरमर्जुन क्लैबमास्मगमपार्थ नैदत्तुयुपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठा परं तप. अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्सामि पूजार्हा वारिसूदन. गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं पैष्यमपीह लोके हत्वार्थकामांस्तु गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्. न चैददिक्मकदरन्नो गरीयो यद्वा जयेम यदि वा नो जयेयुः. यानेव हत्वा न जिजीविषाम सेवस्थिता प्रमुखे धार्तराष्ट्रः. कार्पण्यदोषो बहद स्वभावः पृच्छामि तां धर्मसम्मूढचेदः. यश्रेयसानिश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम्. न हि प्रपश्यामि ममाबनुद्योत् उच्चोगमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमाव सपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यम्. सञ्जय उवाच एवमुक्त ऋषिकेशं गुडाकेश परं दभः न योत्स्य इति गोविन्द मुक्ता तूष्णी बभूवः. तमुवाच ऋषिकेश प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः. श्रीभगवानुवाच अशोचन्यानशोचस्तं प्रज्ञावादांश भाषसे गदासु न गदांसूं च नानुशोचन्ति पण्डितः. न ते वाहं जादुनासं न त्वं नेमे जनाधिपः न चैव न भविष्यामः सर्वे वयमतः परम्. देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति. मात्रा स्पर्शास्तु कौन्तेय शीतोष्णा सुखदुःखदः आगमापायिनो नित्यास्तां स्थितिष्ठस्व भारत. यं हि न व्यदयन्ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोऽमृतत्वाय कल्पते. न सदो विद्यते भावो न भावो विद्यते सदः उभयोरपि दृष्टेन्दो सनायोस्तत्त्वदर्शिभिः. अविनाशी तु तच्चित्ति येन सर्वमिदं तदम् विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति. अन्धवन्त इमे देह नित्यसोक्ता परिशरीरिणः अनाशिनो प्रमेयस्य तस्माद्युत्यस्य भारत. य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते. न जायते म्रियते वा कदाचित् नायं भूतो भविता वा न भूयः. अजो नित्यशाश्वतोऽयं पुराणे न हन्यते हन्यमाने शरीरे. वेदा विनाशिनं नित्यं य एनामजमव्ययम् कथं स पुरुषः पार्थ कं खादयति हन्तिकम्. पांसासि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यानि संयाति नवानि देहि. नैनं चिन्तन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लदयन्त्योपो न शोषयति मारुतः. अच्छोदयम् अद्योः
यमक्लेद्यो शोष्य एव च नित्या सर्वगतस्थाणुरचलोऽयं सनातनः अव्यक्तोऽयमच्छिन्दो यमाविकार्योऽयमुच्यते तस्मादेवं विधित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्मामृतस्य च परिहार्यार्थे न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमत्यानि भारत अव्यक्तानि धनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेन आश्चर्यवदद्धति तदैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्योपेनं वेद न चैव कश्चित् देहि नित्यमवत्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्मपि चावेक्ष्य न विगम्भीतुमर्हसि धर्म्याधियुक्तो श्रेयो अन्यक्षत्रयस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारामपावृतं सुखिना क्षत्रिया पार्थ लभन्ते युद्धमीदृशम् अथ चेत् त्वमिमं धर्म्यं संग्रामं न करिष्यसि तदा स्वधर्मं कीर्तिं हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां सम्भावितस्य चाकीर्तिर्मरणादतिरिच्यते भयाद्राणदु परदं मंसन्ते त्वां महारथः येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अव्याजवादांश्च बहून् वदिष्यन्ति तवाहितः निदन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम्। हरे कृष्णा। माताजी, दर्शिता माताजी, अनम्यूट कीजिए। दर्शिता माताजी, हरे स्टार्ट। कृष्ण माताजी। हतो वा प्राप्यसि स्वर्गै चित्वा वा भोक्ष्यसे महिम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुख दुःखे समे कृत्वा लाभालाभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु बुद्धया युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि नेहा विक्रमणास्तोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनाम् यामिमां पुष्पितां वाचं प्रवदन्त्य विपश्चितः वेदवादरताः पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपरा जन्म कर्म फलप्रदां क्रियाविशेष बहुलां भोगेश्वर्यगतिं प्रति भोगेश्वर्य प्रसक्तानां तया पहृतचेतसां व्यवसायात्मिका बुद्धिः समादौ न विधीयते त्रैगुण्य विषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावानर्थ उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूर्मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि सिद्ध्यसिद्ध्योः समो भूत्वा समत्वं योग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगात् धनञ्जय बुद्धो शरणमन्विच्छ कृपणा फलहेतवः बुद्धियुक्तो जहातीह उपेषु कृतदुष्कृते तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ताः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च
श्रुतिविप्रतिपन्ना ते यदा समाधावचला बुद्धिस्तदा योगमवाप्स्यसि। अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थस्य केशव स्थितधि किं प्रभाषेत किमासीत् व्रजेत किम्। श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते। दुःखेष्वनुद्विग्मनः सुखेषु विगतस्पृहः वीतरागभयक्रोधस्थितधीर्मुनिरुच्यते। यः सर्वत्रानभिस्नेहस्तत्तत् प्राप्य शुभाशुभं नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा भारते चायं कूर्मोऽङ्गानिव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसः सङ्गस्तेषुपजायते सङ्गत्सञ्जायते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति। रागद्वेषवियुक्तैस्तु विषयानिन्द्रियैश्वरन् आत्मवैश्यैर्विधेयात्मा प्रसादमधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिः पर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चा भावयतः शान्तिः अशान्तस्य कुतः सुखम्। इन्द्रियाणां हि चरतां यन्मनो विधीयते तदस्य हरति प्रज्ञां वायुर्नां वमिवाम्भसि। तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता। या निशा सर्वभूतानां तस्यै जागर्ति संयमी यस्यै जाग्रति भूतानि सा निशा पश्यतो मुनेः। आपूर्यमाणमचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे शशान्तिमाप्नोति न कामकामी। विहाय कामान्यः सर्वान् पुमांश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति। एषा ब्राह्मी स्थितः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमुच्यति। ॐ तत्सदिति श्रीमद् उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। हरे कृष्ण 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 हरे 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 राम हरे राम हरे राम हरे राम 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 कृष्ण कृष्ण हरे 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 कृष्ण राम हरे राम हरे राम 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 हरे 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 राम हरे राम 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 हरे हरे राम राम। हरे कृष्णा माताजी। ओम नमो भगवते वासुदेवाय। अथ तृतीयोऽध्यायः कर्मयोगः। अर्जुन उवाच ध्यायसि चेत् कर्मणस्ते मदा बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे
തദേകം വദ നിശ്ചിത്യ യേന ശ്രേയോഹമാപ്നുയാം. ശ്രീഭഗവാനുവാച ലോകേസ്മിൻ ദ്വിവിധാ നിഷ്ഠ പുരാ പ്രോക്താ മയാ നഘ ജ്ഞാനയോഗേന സാംഖ്യാനാം കർമ്മയോഗേന യോഗിനാം ന കർമ്മണാമനാരംഭ നൈഷ്കർമ്മ്യം പുരുഷോസ്നുതേ ന ച സന്യസനാദേവ സിദ്ധിം സമധിഗച്ഛതി നഹി കച്ചിത് ക്ഷണമപി ജാതു തിഷ്ഠത്യ കർമ്മകൃത് കാര്യദേഹ്യവശ കർമ്മ സർവപ്രകൃതിജൈർഗുണൈഃ കർമ്മേന്ദ്രിയാണി സംയമ്യ യ ആസ്തേ മനസാ സ്മരൻ ഇന്ദ്രിയാർത്ഥാൻ വിമൂഢാത്മാ മിഥ്യാചാരഃ स उच्यते യസ്തിന്ദ്രിയാണി മനസാ നിയമ്യാരംഭതേർജുന കർമ്മേന്ദ്രിയൈഃ കർമ്മയോഗം അസക്ത स विशिष्यते നിയതം കുരു കർമ്മത്വം കർമ്മധ്യായോ ഹ്യകർമ്മണഃ ശരീരയാത്രാപി ച തേ ന പ്രസിദ്ധ്യേത കർമ്മണഃ യജ്ഞാർത്ഥാത് കർമ്മണോന്യത്ര ലോകോയം കർമ്മബന്ധനഃ തദർത്ഥം കർമ്മ കൗന്ദേയ മുക്തസംഗസമാചര സഹ യജ്ഞ പ്രജാ സൃഷ്ട്വാ പുരോവാച പ്രജാപതിഃ അനേന പ്രസവിഷ്യത്വം യേഷവോസ്തിഷ്ഠ കാമധുക ദേവാൻ ഭാവയദാനേന തേ ദേവാ ഭാവയന്തു വഃ പരസ്പരം ഭാവയന്തഃ ശ്രേയപരവാപ്സ്യഥ ഇഷ്ടാൻ ഭോഗാൻ കിവോ ദേവാഃ ദാസ്യന്തേ യജ്ഞഭാവിതാഃ തൈർദത്താന പ്രദായേഭ്യോ യോ ഭുക്തേസ്തേന ഏവ സഹ യജ്ഞശിഷ്ടാശിനഃ സന്തോ മുച്യന്തേ സർവകിൽബിഷൈഃ ഉജ്ഞതേഥുകം പാപ യേ പ്രചന്ദ്യാത്മകാരണാത് അന്നാത് ഭവന്തി ഭൂതാനി പർജന്യാദന്ന സംഭവഃ യജ്ഞാത് ഭവതി പർജന്യോ യജ്ഞകർമ്മ സമുദ്ഭവഃ കർമ്മ ബ്രഹ്മോദ്ഭവം വിദ്ധി ബ്രഹ്മാക്ഷര സമുദ്ഭവം തസ്മാത് സർവഗതം ബ്രഹ്മ നിത്യം യജ്ഞേ പ്രതിഷ്ഠിതം ഏവം പ്രവർത്തിതം ചക്രം നാനുവർത്തയതി ഹയഃ അഘായുരീന്ദ്രിയാ രാമോ മോഘം പാർത്ഥ സജീവതി യസ്ത്വാത്മരതിരേവ സ്യാത് ആത്മതൃപ്തഃ മാനവഃ ആത്മന്യേവ ച സന്തുഷ്ട തസ്യ കാര്യം ന വിദ്യതേ നൈവ തസ്യ കൃതേനാർത്ഥോ നാകൃതേനേക കശ്ചന ന ചാസ്യ സർവഭൂതേഷു കച്ചിദർത്ഥവ്യപാശ്രയഃ തസ്മാദസക്ത സതതം കാര്യം കർമ്മ സമാചര അസക്തോ ഹ്യാചരൻ കർമ്മ പരമാപ്നോതി പൂരുഷഃ കർമ്മണൈവ ഹി സംസിദ്ധിം ആസ്ഥിതാ ജനകാദയഃ ലോകസംഗ്രഹമേവാപി സംപശ്യൻ കർത്തുമർഹസി യദ്യദാചരതി ശ്രേഷ്ഠഃ തത്തദേവേതരോ ജനഃ സയത് പ്രമാണം കുരുതേ ലോകസ്തദനു വർത്തതേ നമേ പാർത്ഥാസ്തി കർത്തവ്യം ത്രിഷു ലോകേഷു കിഞ്ചന നാനവാപ്തമവാപ്തവ്യം വർത്തയേവ ച കർമ്മണി യദി ഹ്യഹം ന വർത്തേയം യാതോ കർമ്മണ്യതന്ത്രിതഃ മമ വർത്തമാനുവർത്തന്തെ മനുഷ്യാ പാർത്ഥ സർവശഃ ഉത്സീദേയുരുമേ ലോകാ ന കുര്യാം കർമ്മ ചേദഹം സംകരസ്യ ച കർത്താ സ്യാത്
उपहन्यामि मा प्रजाः सक्ता कर्मण्य विद्वांसः यथा कुर्वन्ति भारत कुर्याद् विद्वांस्तथा सक्तः चिकीर्षुर्लोकसंग्रहं न बुद्धिभेदं जनयेत् अज्ञानां कर्मसंगिनां योषयेत् सर्वकर्माणि विद्वान् युक्तसमाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहंकार विमूढात्मा कर्ता कमिति मन्यते तत्त्वविद्तु महाबाहो गुणकर्म विभागयोः गुणा गुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतेर्गुणसम्मूढः सज्जन्ते गुणकर्मसु तान कृष्णविदो मन्दान् कृष्णविन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशीर्निर्ममो भूत्वा युध्यस्व विगतज्वरः ये मे मदमिदं नित्यम् अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न सूयन्तो मुच्यन्ते तेऽपि कर्मभिः ये त्वे तदभ्यसूयन्तो नानुतिष्ठन्ति मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि नष्टान चेतसः सदृशं चेष्टते स्वस्याः प्रकृतेर्ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रह किं करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नवशमागच्छेत् तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः श्रीभगवानुवाच काम एष क्रोध एष राजोगुणसमुद्भवः महाशनो महापाप्मा विद्धेनमिह वैरिणं धूमेनाव्रियते वह्निः यथादर्शो मलेन च यथोद्भेनावृतो गर्भः तथा तेनेदमावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेणानलेन च इन्द्रियाणि मनोबुद्धिरस्याधिष्ठानमुच्यते एतैर्विमोहयत्येषः ज्ञानमावृत्य देहिनम् तस्मास्त्वमिन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं व्रजहिह्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि परिण्याहुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्तभ्यात्मानमात्मना जहि शत्रुं महाबाहो कामरूपं दुरासदम् ओम तत्सद इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम हरे कृष्ण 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 हरे हरे कृष्ण हरे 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 राम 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 हरे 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 राम हरे राम हरे राम राम राम। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ चतुर्थोऽध्यायः। श्रीभगवानुवाच इमं विवस्वते योगं
प्रोक्तवानाहमव्ययम् विवस्वान् मनवे प्राह मनुरिक्वाक्षवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो विदुः न काले नेह महता योगो नष्टः परन्तप स एवायं मया तेद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं ह्येतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परैर्जन्म विवस्वतः कथमेतद्विजानीयन् त्वमादौ प्रोक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे जन्म कर्म च मे दिव्यं ये वै यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन वीतराग भयक्रोध मन्मया मामुपाश्रिताः बहवो ज्ञानतपसा पूतमद्भावमागताः ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षतः कर्मणां सिद्धि यजन्ता इत देवताः क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः तस्य कर्तारपि मां विद्य कर्तारमव्ययम् न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां यो विजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वः पूर्वान्तरं कृतं क्षिप्रं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात् कर्मण्यो ह्यपि बोधव्यं बोधव्यं च विकर्मणः अकर्मणश बोधव्यं गहना कर्मणो गतिः कर्मण्य कर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु सयुक्त कृष्ण कर्म कृत् यस्य सर्वे समारम्भा काम संकल्प वर्जिताः ज्ञानाग्निदग्ध कर्माणस्तमाहुः पंडितं बुधाः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्यपि प्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यत चित्तात्मा त्यक्ता सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छा लाभ संतुष्टो द्वन्द्वातीतो विमुत्सरः समसिद्धावसिद्धौ च कृत्वापि नानिबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञयाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविर् ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्म कर्म समाधिना दैवामेवापरे यज्ञै योगिनः पर्युपासते
ब्रह्माग्नौ अपरे यज्ञेनैवोपजुह्वति श्रोतादीनिन्द्रियाण्यन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञस्तपो यज्ञ योगयज्ञस्तथा परे स्वाध्यायज्ञाय यज्ञश्च यतयः संश्रिता व्रताः अपाने जुह्वति प्राणं प्राणे पानं तथा परे प्राणपानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहारः प्राणान् प्राणेषु जुह्वति सर्वेऽप्यत्ययज्ञविदो यज्ञक्षपितकल्मषाः यज्ञशिष्टाभृतभुजो यान्ति ब्रह्मा सनातनं नायल्लोकोऽस्य यज्ञस्य कुतोऽन्यः कुरु सत्तम एवं बहुविधा यज्ञ वितत ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेया द्रव्यमयात्यज्ञात् ज्ञानयज्ञः परन्तप सर्वान् कर्मखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपादेक्षन्ति ते ज्ञानिनः तत्त्वदर्शिनः यज्ञात्वा पुनर्मोहं ये वैया यास्यसि पाण्डव येन भूतान्यशेषेण दक्ष्यस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव व्यचिनं सन्तरिष्यसि यथैतांसि समिद्धोऽग्निर्भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रम् इह विद्यते तत्स्वयं योगसंसिद्धिः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परं शान्तिम् अचिरेणाधिगच्छति अज्ञाश्च श्रद्धधानश्च संशयात्मा विनश्यति नायल्लोकोऽस्ति न परो न सुखं संशयात्मनः योगसंन्यस्य कर्माणं ज्ञानसञ्चिन्न संशयम् आत्मवन्तन्न कर्माणि निबध्नन्ति धनञ्जय तस्मात् अज्ञानसम्भूतं हृत्स्नै ज्ञानसिनात्मनः चित्वैनं संशयं योगम् आतिष्ठोत्तिष्ठ भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञान कर्म संन्यास योगो नाम चतुर्थोऽध्यायः। हरे कृष्ण हरे कृष्ण कृष्ण हरे हरे राम हरे राम हरे राम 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 हरे राम राम हरे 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 कृष्ण हरे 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 राम हरे हरे। Mataji, Sachin Prabhuji not there. Chapter 5. Mataji? Hare Krishna. Prabhuji is there or not? No, he is not there. That is why. Okay, I will read. Okay. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Om Sri Paramatmane Namaha. Panchamodhyayah. Arjuna Uvacha. Sannyasam Karmanam Krishna. Unaryogam cha sausasi. Yashreya etayorekam. Tanme bruhi sunishchitam. Sri Bhagavan Uvacha. Sannyasa Karma Yogasya. निश्रेयस कराउभौ तयोस्तु कर्म संन्यास कर्मयोग विशिष्यते नेयस
नित्य संन्यासी यो न द्वेष्टि न कांक्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते सांख्ययोगौ पृथक् बालाः प्रवदन्ति न पण्डिताः एकम् स्थितः संयम सुभयोर्विन्दते फलम् यत् सांख्यै प्राप्यते स्थानं तद्योगैरपि गम्यते एकं सांख्यं च योगं च य पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखमाप्तुम् अयोगतः योगयुक्तो मुनिर्ब्रह्म न चिरेणाधिगच्छति योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मन्येत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अश्नन् गच्छन् स्वपन् स्वसन् प्रलपन् विसृजन् गृह्णन् उन्मिषन् निमिषन्नपि इन्द्रियान् इन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मण्याधाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यतेन स पापेन पद्मपत्रं विवाम्भसा कायेन मनसा बुद्धया केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वात्म शुद्धये युक्त कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्त कामकारेण फले शक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वसि नवद्वारे पुरे देहि नैव कुर्वन्न कार्यं न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तद् अज्ञानं येषां नाशितमात्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परं तन्निष्ठास्तत्परायणाः गच्छन्त्या पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिनि शुनि चैव स्वपाके च पंडिताः समदर्शिनः इहैव तैर्जातः सर्गो येषां साम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् ब्रह्मणि ते स्थिताः न प्ररस्येत् प्रियं प्राप्य नोद्विचेत् प्राप्य च प्रियं स्थिरबुद्धिरसमूढः ब्रह्मविद् ब्रह्मणि स्थितः बाह्यस्पर्शेष्वसक्तात्मा विन्दत्यात्मनि यत्सुखं स ब्रह्मयोगयुक्तात्मा सुखम् अक्षयम् अश्नुते ये हि संस्पर्शजा भोगा दुःख योनय एव ते आदत्यन्वन्तः कौन्तेय न तेषु रमते बुद्धः शक्नोति हैव यशोधुं प्राक्शरीरविमोक्षणात् कामक्रोधोद्भवं वेगं स युक्त स सुखी नरः योऽन्तः सुखोऽन्तरामस्तथान्तर्ज्योतिर् एव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणं रसयक्षीणकल्मषाः छिन्नद्वैधायतात्मानः सर्वभूतरिते हिते रताः कामक्रोध विमुक्तानां यतीनां यतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनाम् स्पर्शं कृत्वा बहिर्बाह्यां चक्षुश्चैवान्तरे भ्रुवोः प्राणापानौ समौ कृत्वा नासाभ्यन्तरचारिणौ यतेन्द्रियौ मनो बुद्धिर्मुनिर्मोक्षपरायणः विगतेच्छा भयक्रोधो यः सदा मुक्त एव सः भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे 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 राम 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 हरे राम हरे राम हरे राम हरे राम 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 हरे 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 राम हरे राम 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 हरे राम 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 हरे राम राम हरे हरे कृष्ण हरे कृष्ण हरे हरे राम राम हरे राम राम हरे कृष्ण
हरे हरे। हरे कृष्णा। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम श्री परमात्मने नमः। अथ षष्ठ अध्यायः ध्यान योगः। श्री भगवान उवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्नि च अक्रियः। यम संन्यासम इति प्राहुर्योगं तं विधि पांडवः न हि असन्न्यस्त संकल्पो योगी भवति कश्चनः। आरुरुक्षो मुने योगं कर्म कारणम् उच्यते योग आरूढस्य तस्यैव शमः कारणम् उच्यते। यदा हि न इन्द्रियार्थेषु न कर्मस्व अनुसज्जते सर्वसंकल्प सन्न्यासी योगारूढस्तद उच्यते। उद्धरेत आत्मना आत्मानं न आत्मानं अवसादयेत् आत्मैव हि आत्मनो बन्धुर् आत्मैव रिपुरात्मनः। बन्धुर् आत्मानं आत्मनस्तस्य येन आत्मैव आत्मना जितः। अनात्मनस्तस्तु शत्रुत्वे वर्तत्व आत्मैव शत्रुतः। जितात्मना प्रशान्तस्य परमात्मा समाहितः। शीत उष्ण दुख सुख दुखेषु तथा मान अपमानयोः। ज्ञान विज्ञान तृप्तात्मा कुटस्थो विजितेन्द्रियः युक्त इति उच्यते योगी समलोष्ट्र अश्मकाञ्चनः। सुहृन् मित्र अरि उदासीन मध्यस्थ द्वेष बन्धुषु साधुष्वपि च पापेषु समबुद्धिर्विशिष्यते। योगी युञ्जित सततात्मानं रहसि स्थितः एकाकी यत् चित्तात्मा निराशी अपरिग्रहः। शुचौ देशे प्रतिष्ठाप्य स्थिरम् आसनम् आत्मनः न अति उच्छ्रितं न अति नीचं चैल अजिन कुशोत्तरम्। तत्रैकाग्रं मनः कृत्वा यत् चित्तेन्द्रिय अक्रियः उपविश्य आसने युज्य योगम् आत्मविशुद्धये। समं काय शिरो ग्रीव धारयन् चञ्चल स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्च अवलोकयन्। प्रशान्तात्मा विगतभिः ब्रह्मचारी व्रते स्थितः मनः संयम्य मच्चितो युक्तः आसीत् मत्परः। युञ्जन्नेव सदात्मानं योगी नियतमानसः शान्ति निर्वाण परमां मत् संस्थाम् अधिगच्छति। नाति अश्नतस्तु योगो अस्ति च एकान्तमनस्नतः न च अति स्वप्नशीलस्य जाग्रतो नैव अर्जुनः। युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्न अवबोधस्य योगो भवति दुःखः। यदा विनयतं चित्तम् आत्मनेव अवतिष्ठते निःस्पृहः सर्वकामेभ्यो युक्त इति उच्यते। यदा यथा दीपो निवातस्थो नेङ्गते सोपमा स्मृता योगिनो यत् चित्तस्य युञ्जितो योगम् आत्मनः। यो उपरमते चित्तं निरुद्धं योगसेवया यत्र चैव आत्मानं पश्यन् आत्मनि तुष्यति। सुखम् आत्यन्तिकं यत् बुद्धि ग्राह्यम् अति इन्द्रियं वेत्ति यत्र न चैवाय स्थितश्चलति तत्त्वतः। यं लब्ध्वा च परं लाभं मन्यते नाधिकं ततः। यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तं विद्या दुःख संयोग वियोग योग्य संगितम्। स निश्चयेन योक्तव्यो योगो अनिर्विण्ण चेतसा संकल्प प्रभावान् कामान् त्यक्त्वा सर्वान् शेषतः। मनसेव इन्द्रिये ग्रामं विनियम्य समन्ततः शनैः परं यद् बुद्ध्या धृति गृह्यत्या आत्मसंस्था मनः कृत्वा न किंचित् अपि चिन्तयेत्। यतो यतो निश्चलति मनः चञ्चलम् अस्थिरं ततस्तो नियम्य तदात्मनेव वशं नयेत्।
प्रशान्तमनसं ह्येनं योगिनं सुखम् उत्तमम् उपैति शान्तिरजसं ब्रह्मभूतम् अकल्मषम् युञ्जन्नेव सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमश्नुते सर्वभूतस्थ आत्मानं सर्वभूतानि च आत्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मां भजेत् तत्त्वम् अस्थितः सर्वथा वर्तमानो अपि स योगी मयि वर्तते आत्मा औपमेन सर्वत्रं समं पश्यति यो अर्जुनं सुखं वा यदि वा दुःखं स योगी परमो मतः अर्जुन उवाच यो अयं योगस्त्वया प्रोक्तं साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वस्ति स्थितिः स्थिराम् चञ्चलं हि मनः कृष्णं प्रमाथि बल वह्यदृढम् तस्याहं निग्रहं मन्ये वायोरिव सुदुष्करम् श्री भगवान उवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंयात्मना योगो दुष्प्राप इति मे मति वश्यात्मना तु यतता शक्यो अवाप्तुम् उपायतः अर्जुन उवाच अयति श्राद्धयोपेतो योगाश्चलितमानसः अप्राप्य योग संसिद्धिं काम गतिं कृष्ण गच्छति कच्छिन्न उभय विभ्रष्टश्छिन्न भ्रमयैव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्राह्मणः पति एतत् मे संशयं कृष्णं छेत्तम् अर्हसि अशेषतः त्वदन्य संशयस्यास्य चेता न हि उपपद्यते श्री भगवान उवाच पार्थ नैवेह नाम अमुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गति तात गच्छति प्राप्य पुण्यकृत्या लोकान् उषित्वा श्वसति समा शुचिनां श्रीमतां गेहे योगभ्रष्टो अभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतत् हि दुर्लभतरं लोके जन्म यत् अदृशम् तत्र तं बुद्धि संयोगः लभते पर्वदेहिकम् यतते च ततो भूयं संसिद्धो कुरु नन्दनम् पूर्व अभ्यासेन तैनेव ह्रियते हि वशोऽपि स जिज्ञासुरपि योगस्य शब्द ब्रह्माति वर्तते प्रयत्नात् मानस्तु योगी संशुद्ध किल्बिषः अनेक जन्म संसिद्धस्ततो याति परां गतिम् तपस्विभ्यो अधिको योगी ज्ञानिभ्यो अपि मतो अधिकः कर्मिभ्यश्च अधिको योगी तस्माद् योगी भवर्जुनः योगिनामपि सर्वेषां मतगतेनान्तरात्मना श्रद्धाव भञ्जते यो मासा मे युक्ततमो मतः ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्ण अर्जुन संवादे ध्यान योगो नाम षष्ठो अध्यायः हरि ओम Hare Krishna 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 Hare Rama Hare Rama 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 Hare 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 Krishna Hare Krishna Hare Rama Hare Rama Hare Hare Ram, Hare Ram, Hare Ram, Hare Krishna, Hare Ram, Hare Ram, Ram Ram, Hare Ram, Hare Ram, Hare Ram, Hare Hare. 7 हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम श्री परमात्मने नमः। अथ सप्तमोऽध्यायः ज्ञान विज्ञान योगः। श्री भगवान उवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः
असंशयं समग्रं मां तथा ज्ञास्यसि तच्छृणु। ज्ञानं तेऽहं सविज्ञानम् इदं वक्ष्याम्यशेषतः। यज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्ययमवशिष्यते। मनुष्याणां सहस्रेषु कच्चिद्यतति सिद्धये यततामपि सिद्धानां कच्चिन्मां वेत्ति तत्त्वतः। भूमिरापो नलो वायुः कं मनो बुद्धिरेव च अहंकारा इति यं मे भिन्ना प्रकृतिरष्टधा। अपरेयामि तस्त्वन्यां प्रकृतिं विद्धि मे परां। जीवभूतां महाबाहो ययेदं धार्यते जगत् एतद्योनिनि भूतानि सर्वाणीत्युपधारय। अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चिदस्ति धनञ्जय। मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव। रसोऽहमस्मि कौन्तेय प्रभास्मि शशिसूर्ययोः। प्रणवः सर्ववेदेषु शब्दः के पौरुषं ऋषु। पुण्यो गन्धा स्मृति पृथिव्यां च तेजश्चास्मि विभावसो। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं। बुद्धिर्बुद्धिमतामस्मि तेजस्तेजस्विनामहम्। बलं बलवतां चाहं कामरागविवर्जितं। धर्मविरुद्धो भूतेषु कामोऽस्मि भरतर्षभा। ये चैव सात्विका भावा राजसास्तामसाश्च ये मत्ता एवेति तान् विद्धि न त्वं तेषु ते मयि। त्रिभिर्गुणमयै भावैः एभिः सर्वमिदं जगत् मोहितं नाभिजानाति मामेभ्यः परमव्ययम्। दैवी ह्येष गुणमयी मम माया दुरत्यया। मामेवाये प्रपद्यन्ते मायामेतां तरन्ति ते। न मां दुष्कृति नो मूढाः प्रपद्यन्ते नराधमाः। मायया प्रहृतज्ञाना आसुरं भावमाश्रिताः। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन। आर्तो जिज्ञासुरर्ताप्ति ज्ञानी च परतर्षभा। तेषां ज्ञानि नित्ययुक्ता एकभक्ति विशिष्यते। प्रियो हि ज्ञानि नित्यर्थम् अहं स च मम प्रियः। उदारा सर्व एवैते ज्ञानी त्वात्मैव मे मताम्। आस्थितः स हि युक्तात्मा मामेवानुत्तमां गतिम्। बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते। वासुदेव सर्वमिति स महात्मा सुदुर्लभः। कामैस्तैस्तैर्हृतज्ञानाः प्रपद्यन्तेऽन्यदेवताः। तं नियममास्ताय प्रकृत्या नियताः स्वया। यो यां तनु भक्तः श्रद्धयार्चितुमिच्छति तस्याचलां श्रद्धां तामेव विददाम्यहम्। सतया श्रद्धया युक्तः तस्याराधनमीह्यते। लभते च ततः कामान् मयैवाविहितान् हितान्। अन्तवत्तु फलं तेषां तद्भवत्यल्पमेधसां। देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि। अव्यक्तं व्यक्तिमापन्नं मन्यन्ते मामबुद्धयः। परं भावमजानन्तो ममाव्ययमनुत्तमम्। नाहं प्रकाश सर्वस्य योगमाया समावृतः। मूढोऽयं नाभिजानाति लोको मामजमव्ययम्। वेदाहं समतीतानि वर्तमानानि चार्जुन। भविष्यानि च भूतानि मां तु वेद न कश्चन। इच्छाद्वेष समुत्थेन द्वन्द्वमोहेन भारत। सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप। यो येषां स्वन्तगतं पापं जनानां पुण्यकर्मणां
ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मा दृढव्रताः जरामरणमोक्षाय मामाश्रित्य यदन्ति ते ब्रह्म तद्विदुः कृष्णम् अध्यात्मा कर्म चाखिलम् साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकालेऽपि च मां ते विदुर्युक्तचेतसः। ओम तत्सदिति श्रीमद्भगवद्गीता सुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञान विज्ञान योगो नाम सप्तमोऽध्यायः। हरे कृष्ण हरे कृष्ण हरे कृष्ण कृष्णा कृष्ण हरे हरे कृष्ण कृष्ण हरे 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 राम हरे राम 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 हरे हरे राम हरे हरे कृष्ण हरे हरे कृष्ण हरे राम हरे राम राम हरे राम राम हरे राम हरे राम हरे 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 कृष्ण हरे हरे कृष्ण। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ अष्टमोऽध्यायः अक्षर ब्रह्म योगो नाम। अर्जुन उवाच किं तद्ब्रह्म किं अध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदेवं किमुच्यते अधियज्ञ कथं कोत्र देहोऽस्मिन् मधुसूदन प्रियाण कथं ज्ञेयोऽसि नियतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवकरो विसर्गकर्म संगितः अधिभूतं क्षरो भावः पुरुषश्चाधिदेवतम् अधियज्ञोऽहमेवात्र देहे देहभृतां वर अन्तकाले च मामेव स्मरन्मुक्त्वा कलेवरम् यः प्रीति समद्भावै याति नास्त्यत्र संशयः यं यं स्मरन् भावन् त्यजत्यन्ते कलेवरम् तन्तमेवेति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामनुस्मर युद्ध च मयि अर्पितमनो बुद्धिर्मामे वैश्यस संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणं मनुशासितारम् अणुरणीयात्मनुस्मरेद्य सर्वस्य दातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परिस्तात् प्रयाणकाले मनसा जलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये समावेश्य सम्यक् सतं परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यदयतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तते पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोरुद्धि निरुध्य च मूर्धन्याधाय आत्मनः प्राणम् आस्थितो योगधारणम्
ओम इत्येकाक्षरं ब्रह्म विहारन् मामनुस्मरन् यः प्रियाति त्यजन् देहं स याति परमां गतिम् अनन्यचेता सततं यो मां स्मरति नित्यश तस्याहं सुलभ पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयम शाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताः ब्रह्मभुवनलोका पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुग पर्यन्तम् अहर्यद् ब्रह्मणो विदुः रात्रिय युग सहस्रान्तान् तेहो रात्रिविदो जनाः अव्यक्ताद्व्यक्त्य सर्वा प्रभवन्त्यहरागमे रात्र्यगमे प्रलीयन्ते तत्रैवाव्यव्यक्तसंज्ञिके भूतग्रामस्य एवायं भूत्वा भूत्वा प्रलीयते रात्र्यगमे वशः पार्थ प्रभवत्यहरागमे परस्तस्मात्तु भावोऽन्यो व्यक्तो व्यक्तात् सनातनः यत् सर्वेषु भूतेषु न स यत्सु न विनश्यति अव्यक्तोऽक्षर इत्युक्तः तमाहु परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषस्य परः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वमिदं ततम् यत्र काले त्वनावृतम् आवृतं चैव योगिनः प्रियाता यान्ति तं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्ल षड्मासा उत्तरायणम् तत्र प्रियाता गच्छन्ति ब्रह्म ब्रह्म विदो जनाः धूमो रात्रिस्तथा कृष्ण षण्मासा दक्षिणायनम् तत्र चान्द्रमासं ज्योतिर्योगी प्राप्य निवर्तते शुक्ल कृष्णो गति हेते जगत शाश्वते मते एकया यात्य नावृतम् अन्यया वर्तते पुनः नेते सरति पार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् पुण्यफलं प्रदृष्टुम् अत्येति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्णार्जुन संवादे अक्षर ब्रह्म योगो नाम अष्टमोऽध्यायः। हरे कृष्ण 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 हरे कृष्ण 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 हरे हरे राम हरे राम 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 हरे हरे कृष्ण हरे राम हरे राम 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 हरे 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 राम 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 हरे हरे कृष्ण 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 हरे राम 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 हेलो ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ रहस्यतमज्ञान योगो नाम नवमोऽध्यायः। श्री भगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्याम्यनसूयवे ज्ञानो विज्ञानसहितं यज्ञात्वा मोक्षसे शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमम्
विदितमम् प्रत्यक्षावगमन् धर्म्यं Hare सुसुखं Krishna, Prabhuji. Hare Krishna, please wait. The screen is Hello. not been shared. 1 minute. 1 minute. Yes. The screen is shared. Should I Yes, start you can from the start, beginning? Prabhuji. Should I Yes, start yes, from yes, the beginning? start, Prabhuji. Yes, yes. Om Shri Paramatmane Namaha. Srimad-Bhagavad-Gita Ata Rasya Tamajnana Yogo Nama Namodhyayah. Shri Bhagavan Vacha Idam Te Guhyatamam Pravakshyam Yanasuyave Jnana Vijnana Saitai Yajñatva Mokshase Shubhat Rajavidya Rajaguhyam Pavitramidamuttamam Pratyakshavagamam Dharmyam Susukam Kartumavyayam Ashadadhana Purusha Dharmasyasya Parantapa Aprapyaman Nivartante Mrityu Samsara Vartmani Maya Tatamidham Sarvai Jagadavyaktamurtina Masthani Sarvabhutani Na Chahanteshvavastitaha Na Chamastani Bhutani Pashyami Yogamaishwaram Bhutabhranna Cha Bhutasto Mamatma Bhutabhavanaha Yatakashastito Nityam Vayu Sarvatra Go Mahan Tatha Sarvani Bhutani Mastani Tupataraya Sarvabhutani Kanteya Prakatyayanti Mamikam Kalpakshe Punastani Kalpado Srajamyaham Prakatim Samavastabhya Visrajami Punah Punaha Bhutagramamam Krasnam Avasham Prakratir Vashat Nachamantani Karmani Nibadnanti Dhananjaya Udasinam Asaktanteshu Karmasu Mayadhyakshena Prakritis Suyate Sacharacharam Etunanina Kaunteya Jagat Viparivartate Avajananti Mam Moda Manushin Tanumashritam Param Bhava Majananto Mama Bhutamaheshwaram Moghasha Mogha Karmano Mogha Jnana Vichetasaha Rakshasi Masurin Chaiva Prakritim Mohinim Shitaha Mahatmanastamam Partha Daivim Prakritimashritah Bhajantyananya Manaso Jnatva Bhutadi Mavyayam Satatan Kirtayanto Mai Yatantascha Dradav Vrataha Namasyantascha Mam Bhaktya Nitya Yukta Upasate Jnana Yajnena Chapyanye Yajanto Mamapasate Ekatvena Pratatvena Baudha Vishwato Mukam Ankratarham Yajnas Sadahamaham Mantrohamami Vajyam Amagnirham Utam Pitahamasya Jagato Mata Dhata Pitamaha Vejyam Pavitramokara Raksama Yajurevacha Gatirbhartha Prabhu Sakshi Nivasa Sharanam Surat Prabhava Pralayastanan Nidanam Bijamavyayam Tapamyahamaham Varshan Nighannamyasrajamicha Amritai Chaiva Mrityuscha Sada Sachahamarjuna Traividya Mam Somapa Puta Papa Ajnairistva Sargatim Prarthayanti Te Punyamasatya Surendra Lokam Ashnanti Divya Divideva Bhoghan Etam Bhuktva Sargalokam Vishalam Chine Punye
मर्त्यलोकं विशन्ति एवं त्रयी धर्ममनः प्रपन्ना गतागतं कामकामा लभन्ते अनन्यश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम् ये पन्यदेवता भक्ता यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्य विधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति तत्त्वेनातश्चमन्ति ते यान्ति देवव्रता देवान् पितॄन् यान्ति पितृव्रता भूतानि यान्ति भूतेज्य यान्ति मद्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपरतम् अस्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो मामुपैष्यसि समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियः ये भजन्ति मां भक्त्या मयि ते तेषु चाप्यहम् अपि चेत् सुदाचारो भजते मामनन्तात् साधुरेव समन्तव्यः सम्यक् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वच्छान्तिं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्त प्रणश्यति मां हि पार्थव्यपाश्रित्य येऽपि पापयोनयः स्त्रियो वेश्यास्तथा शूद्रास् तेऽपि यान्ति परां गतिम् किं पुनर्ब्राह्मणाः पुण्या भक्ता राजर्षयस्तथा अनित्यमसुखं लोकम् इमं प्राप्य भजस्व माम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु मामी वैश्यसि युक्त्वैवम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे रहस्यतमज्ञानयोगो नाम हरे कृष्ण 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 हरे कृष्ण हरे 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 राम Chapter 10 Vijaya Mataji. हरे कृष्ण माता जी। ओम श्री कृष्ण परमात्मने नमः। ओम नमो भगवते वासुदेवाय। अथ दशमोऽध्यायः विभूति योगः। श्री भगवानुवाच भूय एव महाबाहो शृणु मे परमं वच यत्तेऽहं प्रीयमाणाय पश्यामि हितकामया न मे विदुः सुरगणाः प्रभवं न महर्षयाः अहमादिर्हि देवानां महर्षीणां च सर्वशः यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढ समर्थेषु सर्वपापै प्रमुच्यते बुद्धिज्ञानमसम्मोहः क्षमा सत्यं दमा शमाः सुखं दुःखं भावो अभावो भयं चाभयमेव च अहिंसा समता तुष्टिः तपोदानं यशो यशः भवन्ति भावो भूतानां मत्त एव पृथिवीताः महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता
येषां लोक इमां प्रजा एतां विभूतियोगं च मम यो वेत्ति तत्त्वतः सो अविकम्पेन योगेन युञ्जते नात्र संशयः अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गदा प्राणा बोधयन्त परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च रमन्ति च तेषां सततयुक्तानां भजतां प्रीतिपूर्वकं ददामि बुद्धियोगं तं येन माम् उपयान्ति ते तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयम्यात्मभावस्तो ज्ञानदीपेन भास्वता अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्तां ऋषय सर्वे देवर्षि नारदस्तथा आसिदो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतदृतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवान् दानवाः स्वयमेवात्मानमात्मानं वेत्तत्वं पुरुषोत्तमा भूतभावन भूतेश देवदेव जगत्पदे वर्तुमर्हस्य शेषेण दिव्याख्यात्मविभूतयः याभिर्विभूतिभिर्लोकान् इमां स्वां व्याप्य तिष्ठसि कथं विद्यामहं योगी त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्तोऽसि भगवन्मया विस्तरणात्मनो योगं विभूतिं च जनार्दन भूय कथय तृप्तिर्हि शृण्वतो नास्ति मे मृदम् श्रीभगवानुवाच हन्तते कथयिष्यामि दिव्याह्यात्मविभूतयाः प्रधान्यत कुरु श्रेष्ठ नास्त्यन्तो विस्तरस्य मे अहमात्मा गुडाकेश सर्वभूष भूताशयस्थिताः अहमादिश्च मध्यं च भूतानाम् अन्त एव च आदित्यानाम् अहं विष्णुर्ज्योतिषां रविरं सुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानाम् अस्मि वासवा इन्द्रियाणां मनश्चास्मि भूतानाम् अस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां वसूनां पावकश्चास्मि मेरुशिखरिणामहं पुरोदसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनामहं स्कन्द सरसामस्मि सागरः महर्षीणां भृगुरहं गिरामस्मेघमक्षरं यज्ञानां जपयज्ञोऽस्मि स्थावराणां हिमालयः अश्वत्थ सर्ववृक्षाणां देवर्षीणां च नारदाः गन्धर्वाणां चित्ररथाः सिद्धानां कपिलो मुनिः उच्चैस्रवस्वमश्वानां विद्धि माम् अमृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् आयुधानामहं वज्रं धेनुना अस्मि कामदो प्रजनश्चास्मि कन्दर्पः सर्पाणाम् अस्मि वासुकीः अनन्दश्चास्मि नागानां वरुणो यादसामहं पितॄणाम् आर्यमा चास्मि यमसंयदामहं प्रह्लादश्चास्मि दैत्यानां कालकालयदामहं मृगाणां च मृगेन्द्रोऽहं वैनदेयश्च पक्षिणां पवनपवदामस्मि रामशस्त्रभृदामहं दशानां मकरश्चास्मि त्रोदशामस्मि जाह्नवी सर्गाणाम् आदिरन्धश्च मध्यं चैवाहमर्जुन आध्यात्मविद्यानां पादप्रवददामहम् अक्षराणाम् अकारोऽस्मि द्वन्द्वसमासिकस्य च अहमेवाक्षय कालो दाताहं विश्वतो मुखः मृत्यु सर्वहरश्चाहम् उद्भवश्च भविष्यतां कीर्ति श्रीर्वाक्नारीणां
मृदिर्मेधा धृतिक्षमा बृहस्साम तदा साम्नां गायत्री छन्दसामहं मासाना मार्गशीर्षोऽहं ऋतूनां कुसुमाकारः द्युतं चलेदामस्मि तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्यं सत्यवदामहं कृष्णीनां वासुदेवोऽस्मि पाण्डवानां धनञ्जयः मुनीनाम् अप्यहं व्यासः कवीनाम् उष्णा कविः दण्डोदमेधामस्मि नीतिरस्मि जिगीषदां मौनं चैवास्मि गुह्यानां ज्ञानं ज्ञानवतामहं यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यस्य मायाभूतं चराचरं नान्दोऽस्ति मम दिव्यानां विभूतीनां परन्दभ एतत्तद्देश प्रोक्तो विभूतिर्विस्तरो मया यद्यद् विभूतिमत्सत्त्वं श्रीमधुर्जितमेव वा यत्तदेवावगच्छत्वं मम तेजोंस सम्भवम् अद बहुनैतेन किं ज्ञातेन तवार्जुन पृष्ठभ्याहमिदं कृष्णं तेगंशेन स्थितो जगत् ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे विभूति योगो नाम अध दशमोऽध्यायः। हरे कृष्ण हरे कृष्ण कृष्ण हरे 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 राम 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 हरे हरे राम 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 कृष्ण हरे कृष्ण कृष्ण हरे हरे राम राम हरे हरे राम हरे राम हरे हरे राम हरे हरे कृष्ण कृष्ण राम हरे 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 राम हरे राम हरे हरे राम हरे कृष्ण Thanks, Chitra Mataji. She has shared the screen till now. Now, Nagvani Mataji is sharing the screen. Now, the 11th chapter will be recited by Krishna Kumari Mataji. Please unmute yourself. Krishna Kumari Mataji. हरे कृष्ण ओम Hare Krishna. श्री परमात्मने नमः अथ एकादशोऽध्यायः विश्वरूप संदर्शन 1 minute, Mataji, 1 minute. Mataji, Hare Krishna Mataji, 1 minute. Let us share the screen. We'll wait for it. Mataji, 11th chapter. Thank you, Mataji. Thank you. Yes, start, Mataji. ओम श्री परमात्मने Krishna Kumari, नमः start. Am I audible? Yes, yes, Mataji, you can start. Yeah. ओम श्री परमात्मने नमः श्रीमद्भगवद्गीता अथ एकादशोऽध्यायः विश्वरूप संदर्शन योगः अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंहितं यत्त्वयोक्तं वचस्तेन मोहोऽयं विगतो मम भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया तत्त्वकमलपत्राक्ष माहात्म्यामपि चाव्ययम् एवमेतद्युतात् तत्त्वम् आत्मानं परमेश्वरा द्रष्टुमिच्छामि ते रूपम् ऐश्वरं पुरुषोत्तमा मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्री भगवानुवाच
पश्य मे पार्थरूपाणि शतशोतसहस्रशः नानाविधानि दिव्यानि नानावर्णाकृतीनि च पश्यादित्यान् वसून् रुद्रान् अश्विनौ मरुतस्तदा बहुन्यदृष्टपूर्वाणि पश्चाश्चर्याणि भारताम् इहैकस्तैं जगत्कृत्स्नं पश्याद्य सचराचरम् मम देहे गुडाकेशा यच्चन्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् संजय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परमं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकाद्भुतदर्शनम् अनेकदिव्यावरणन् दिव्यानेकोद्यतायुधम् दिव्यमाल्याम्बरधरन् दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवम् अनन्तं विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थिता यदि भासदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्तैं जगत्कृत्स्नं प्रविभक्तमनेकदा अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टो हृष्टरोमा धनञ्जया प्रणम्य शिरसा देवं कृताञ्जलिरभाषत अर्जुन उवाच पश्य मे देवांस्तव देवदेहे सर्वांस्तदा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थं ऋषीश्च सर्वानुरगांश्च दिव्यान् अनेकबाहुधरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपं नान्तन्न मध्यन्न पुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपा किरीटिनं गदिनं चक्रिणं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्ष्यं समन्तात् दीप्तानलार्क्याद्युतिमप्रमेयम् त्वमक्षरं परमं वेदितव्यं त्वमस्य विश्वस्य परन्निधानम् त्वमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तमनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम् द्यावा पृथिव्योरिदिमन्तरं हि व्याप्तं त्वयोक्तेन दिशश्च सर्वाः दृष्ट्याद्भुतं रूपमुग्रं तवेदं लोकत्रयं प्रव्यथितं महात्मन् अमीहि त्वां सुरसङ्गविशन्ति केचिद्भीता प्राञ्जलयो गृह्णन्ति स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्या वसवो ये च साध्या विश्वेशिनो मरुतश्चोष्मपाश्च गन्धर्वयक्षासुरसिद्धसङ्गा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे रूपं महत्ते बहुवक्त्रनेत्रं महाबाहो बहुबाहुर्पादं बहुधरं बहुदंष्ट्रकरालन् दृष्ट्वा लोकाः प्रव्यथितास्तदाहम् नभस्पर्शन् दीप्तमनेकवर्णं
व्याख्याननन्दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यदितान्तरात्मा धृतिन्न विन्दामि शमं च विष्णो दंश्राकरालानि च ते मुखानि दृष्ट्वैव कालानस नलसन्निपानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवासा अमी च त्वां धृतराष्ट्रस्य पुत्रान् सर्वे सहैवावनिपालसङ्गैः भीष्मो द्रोणसूतपुत्रस्तदासौ सहस्मदीयैरपि योधमुख्यैः वक्त्राणि ते त्वरमाणा विशन्ति दंश्राकरालानि भयानकानि केचिद्विलग्ना दशनान्तरेषु सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः यदा नदीनां बहवोऽम्बुवेगास् समुद्रमेवाभिमुखा द्रवन्ति तदा तवामि नरलोकवीरा विशन्ति वक्त्राण्यभिज्वलन्ति यदा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नाशाय समृद्धवेगाः तदैव नाशाय विशन्ति लोकास् तवापि वक्त्राणि समृद्धवेगाः लेलीयसे ग्रहमाणः समन्ताल् लोकान् समग्रान् वदनैज्ज्वलब्धिः तेजोभिरापूर्य जगत्समग्रं भासस्तवोग्राः प्रतपन्ति विष्णो आख्याहि मे को भवानुग्ररूपो नमोऽस्तु ते देववर प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यन् न हि प्रजानामि तव प्रवृत्तिम् श्रीभगवानुवाच कालोऽस्मि लोकक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिह प्रवृत्तः ऋतुभित्वान्न भविष्यन्ति सर्वे एव स्थिताः प्रत्यनिकेषु योधा तस्मात् त्वमुत्तिष्ठ यशो लभस्य जित्वा शत्रून् भुङ्क्ष राज्यं समृद्धं मयैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणैं च भीष्मैं च जयद्रथैं च कर्णं तदान्यानपि योधवीरान् मया हतां स्वयं जयिमा व्यदिष्टा युध्यस्व जेतासिरणे सपत्नान् संजय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जलिर्वेपमानः किरीटी नमस्कृत्वा भूय एवाह कृष्णं सदद्गदं भीतभीतः प्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तव प्रकीर्त्या जगत्प्रवृष्यत्यनुरज्यते च रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः कस्माच्च तेन न मेरन् महात्मन् गरीयसे ब्रह्मणोऽप्यादिकर्त्रे अनन्तदेवेश जगन्निवास त्वमक्षरं सदसत्तत्परं यत् त्वमादिदेव पुरुषः पुराणास् त्वमस्य विश्वस्य परन्निधानं वेत्तासि वेद्यं च परं च धाम त्वया तमं विश्वमनन्तरूपा वायुर्यमोऽग्निवरुण शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्रकृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादत पृष्ठतस्ते नमोऽस्तु ते सर्वत एव सर्वा अनन्तवीर्यामितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वः
नकेति मत्वा प्रसभं यदुक्तं हे कृष्ण हे यादव हे सखेति अजानता महिमानां तवेदं मया प्रमादात् प्रणयेन वापि यच्चापहासार्थमसत्कृतोऽसि विहारशय्यासनभोजनेषु एको तवाप्यच्युत तत्समक्षन् तक्षाम्यते तक्षामये त्वामहमप्रयेमेयम् पितासि लोकस्य चराचरस्य त्वमस्य पूज्यस्य गुरुर्गरीयान् न त्वसमोऽस्त्वद्व्यधिकुतोऽन्यो लोकत्रये प्रतिमा प्रभावा तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहिमीशमीड्यं पितेव पुत्रस्य सखेव सुख्युः प्रियार्षि देव सोढुम् अदृष्टपूर्वं वृषितोऽस्मि दृष्ट्वा भयेन च प्रव्यथितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवासा किरीटिनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते श्रीभगवानुवाच मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शितमात्मयोगात् तेजोमयं विश्वमनन्तमाद्यं यन्मे त्वदन्येन द्रष्टुपूर्वं न वेदयज्ञाद्ययैर्न दानैर्न च क्रियाभिर्न तपोभिरुग्रैः एवं रूपा शक्य अहं नृलोके द्रष्टुं त्वदन्येन कुरु प्रवीरा मा ते व्यदामा च विमूढभावो दृष्ट्वा रूपं घोरमिदृन्मनेदम् व्यपेतभिप्रीतमनाः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य संजय उवाच इत्यर्जुनं वासुदेवस्तदोक्त्वा स्वकं रूपं दर्शयामास भूयः आश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्वहात्मा अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेताः प्रकृतिं गतः श्रीभगवानुवाच सुदुर्दर्शनमिदं रूपं दृष्टवानसि यन्मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः नाहं वेदैर्न तपसा न दानेन च जेज्यया शक्य एवं विदो द्रष्टुं दृष्टवानसि मां यथा भक्त्या त्वनन्यया शक्या अहमेवं विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टुं च परन्तप मत्कर्म कृत्मत् परमो मद्भक्तसङ्गवर्जितः निर्वै सर्वभूतेषु यः स मामेति पाण्डव ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे विश्वरूपदर्शनयोगो नाम एकादशोऽध्यायः हरे ॐ कृष्ण हरे कृष्ण हरे कृष्ण हरे हरे राम हरे हरे राम हरे राम हरे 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 कृष्ण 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 हरे हरे कृष्ण हरे कृष्ण हरे कृष्ण राम हरे हरे राम राम हरे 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 राम हरे राम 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 हरे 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 कृष्ण हरे राम हरे राम हरे राम हरे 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 Prabhuji, chapter 12, Abhinav Prabhuji. He's not there, it seems.
हरे कृष्णा. ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय. ओम नमो भगवते वासुदेवाय. ओम श्री परमात्मने नमः. द्वादशोऽध्यायः. अर्जुन उवाच एवं सततयुक्ताये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः. श्रीभगवानुवाच मया वेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेतः ते मे युक्ततमा मताः. ये त्वेक्षरम् अनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गम् अचिन्त्यं च कुटस्थम् अचलं ध्रुवं संनियामेन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः. क्लेशोऽधिकातरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते. ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धरता मृत्यु संसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम्. मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवशिष्यसि मय्येव अत ऊर्ध्वं न संशयः. अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः माम् इच्छाप्तुं धनञ्जय. अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थम् अपि कर्माणि कुर्वन् सिद्धिम् अवाप्स्यसि. अथैतदप्यसक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्. श्रेयो हि ज्ञानमभ्यासात् ज्ञानात् ध्यानम् अभिशिष्यते ध्यानात् कर्मफलत्यागः त्यागात् शान्तिः अनन्तरम्. अद्वेष्टा सर्वभूतानां मैत्र करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी सन्तुष्टः सततं योगी यत्तात्मा दृढनिश्चयः. मय्यार्पितमनो बुद्धिर्यो मद्भक्तः स मे प्रियः. यस्मान्नोद्विचते लोको लोकान्नोद्विचते च यः हर्षामर्षभयोद्वेगैर्मुक्तो यस च मे प्रियः. अनापेक्ष सुचिर्दक्ष उदासीनो गतः व्यथाः सर्वारंभ परित्यागी यो मद्भक्तः स मे प्रियः. यो न हर्षति न द्वेष्टि न शोचति न कांक्षति शुभाशुभ परित्यागी भक्तिमान् स मे प्रियः. समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्ण सुख दुःखेषु समसंग विवर्जितः. तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् भक्तिमान् मे प्रियो नरः. ये तु धर्मामृतमिदं यथोक्तं पर्युपासते श्रद्धधाना मत्परमा भक्तास्तेतीव मे प्रियाः. ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्याया योगशास्त्रे श्रीकृष्णार्जुन संवादे भक्ति योगो नाम द्वादशोऽध्यायः. हरे कृष्ण हरे कृष्ण हरे हरे राम हरे राम राम हरे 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 राम हरे राम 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 हरे हरे Chapter 13 Navneet Rai. Please unmute Mataji. Hare Krishna. Start Mataji. हरे कृष्ण प्रभु. ओम श्री परमात्मने नमः. श्रीमद्भगवद्गीता अथ त्रयोदशोऽध्यायः. अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञमेव च एतद्वेदितुमिच्छामि ज्ञानैर्ज्ञेयं च केशव. श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रमित्यभिधीयते एतद्यो वेत्ति तं प्राहुः क्षेत्रज्ञ इति तद्विदः. क्षेत्रज्ञै चापि मां विद्धि
सर्वक्षेत्रेषु भारत क्षेत्रक्षेत्रज्ञयोर्ज्ञानै यत्तज्ज्ञानं मतं मम तत्क्षेत्रं यच्च यादृक् च यद्विकारि यतश्च यत् स च यो यत्प्रभावश्च तत्समासेन मे शृणु ऋषिभिर्बहुधा गीतैः छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः महाभूतान्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणि दशैकैः च पञ्चचेन्द्रियगोचराः इच्छा द्वेषः सुखं दुःखं संघातश्चेतना धृतिः एतच्छेत्रं समासेन सविकारमुदाहृतम् अमानित्वमदम्भित्वम् अहिंसा क्षान्तिरार्जवम् आचार्योपासनं शौचं स्थैर्यमात्मविनिग्रहः इन्द्रियार्थेषु वैराग्यम् अनहङ्कार एव च जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम् असक्तिरनभिष्वङ्गः पुत्रदार गृहादिषु नित्यै च समचित्तत्वम् इष्टानिष्टोपपत्तिषु मयि चानन्ययोगेन भक्तिरव्यभिचारिणी विविक्तदेशसेवित्वम् अरतिर्जनसंसदि अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तम् अज्ञानं यदतोऽन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि यज्ज्ञात्वामृतमश्नुते अनादिमत्परं ब्रह्म न सत्तन्नासदुच्यते सर्वतः पाणिपादं तत् सर्वतोक्षिशिरोमुखं सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् असक्तं सर्वभृच्चैव निर्गुणं गुणभोक्तृ च बहिरन्तश्च भूतानाम् अचरैचरमेव च सूक्ष्मत्वात् तत् विज्ञेयं दूरस्थै चान्तिके च तत् अविभक्तै च भूतेषु विभक्तमिव च स्थितं भूतभर्तृ च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिस्तमसः परमुच्यते ज्ञानै ज्ञेयै ज्ञानगम्यं हृदि सर्वस्य विष्ठितम् इति क्षेत्रं तथा ज्ञानै ज्ञेयै चोक्तं समासतः मद्भक्त एतद्विज्ञाय मद्भावायोपपद्यते प्रकृतिं पुरुषै चैव विध्यनादि उभावपि विकारांश्च गुणांश्चैव विद्धि प्रकृतिसम्भवान् कार्यकरणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषः सुख दुःखानां भोक्तृत्वे हेतुरुच्यते पुरुष प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजान् गुणान् कारणं गुणसङ्गोऽस्य सदसद्यो निजन्मसु उपद्रष्टानुमन्ता च भर्ता भोक्ता महेश्वरः परमात्मेति चाप्युक्तो देहेऽस्मिन् पुरुषः परः य एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयोऽभिजायते ध्यानेनात्मनि पश्यन्ति केचिदात्मानमात्मना अन्ये सांख्येन योगेन कर्मयोगेन चापरे अन्ये त्वेवमजानन्तः श्रुत्वान्येभ्य उपासते तेऽपि चातितरन्त्येव मृत्युं श्रुतिपरायणाः यावत् संजायते किञ्चित् सत्त्वं स्थावरजङ्गमं क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यन्तं यः पश्यति स पश्यति समं पश्यन् हि सर्वत्र समवस्थितमीश्वरं न हि नस्त्यात्मनात्मानं ततो याति परां गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति यदा भूतपृथग्भावम् एकस्थमनुपश्यति तत एव च विस्तारं ब्रह्म सम्पद्यते तदा अनादित्वान् निर्गुणत्वात् परमात्मायमव्ययः
शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यथा सर्वगतं सौक्ष्म्यादाकाशन्नोपलिप्यते सर्वत्रावस्थितो देहे तथात्मानोपलिप्यते यथा प्रकाशयत्येकः कृत्स्नल्लोकमिमं रविः क्षेत्रं क्षेत्री तथा कृत्स्नं प्रकाशयति भारत क्षेत्रक्षेत्रज्ञयोरेवम् अन्तरञ्ज्ञानचक्षुषा भूत प्रकृति मोक्षै च ये विदुर्यान्ति ते परम्। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे क्षेत्र क्षेत्रज्ञ विभाग योगो नाम त्रयोदशोऽध्यायः। हरे कृष्ण हरे कृष्ण कृष्ण हरे कृष्ण हरे हरे राम हरे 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 राम राम हरे राम राम कृष्ण हरे कृष्ण राम हरे राम राम हरे राम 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 हरे हरे राम हरे कृष्ण हरे कृष्ण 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 हरे हरे राम हरे राम हरे हरे चैप्टर 14 विजय कुमारी माता जी। हरे कृष्ण माता जी। हरे कृष्ण हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्ण परमात्मने नमः। श्रीमद्भगवद्गीता अथ चतुर्दशोऽध्यायः गुणत्रय विभाग योगः। श्री भगवानुवाच परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यज्ञात्वा मुनयः सर्वे पदां सिद्धिं विदो गदाः इदं ज्ञानम् उपाश्रित्य मम साधर्म्यमागताः सर्गेऽपि न उपजायन्ते प्रलये न व्यथन्ति च मम योनिर्महद्ब्रह्म तस्मिन् गर्भं दधाम्यहम् सम्भवा सर्वभूतानां ततो भवति भारत सर्वयोनिषु कौन्तेय मूर्तय भवत सम्भवन्ति या तासां ब्रह्म महत्योनि अहं बीजप्रदपिता सत्त्वं रजस्तम इति गुणा प्रकृति सम्भवाः निबध्नन्ति महाबाहो देहे देहिनमव्ययम् तत्र सत्त्वं निर्मलत्वात् प्रकाशकं मनामयं सुखसङ्गेन बध्नाति ज्ञानसङ्गेन चानघा रजो रागात्मकं विद्धि तृष्णासङ्गसमुद्भवं तन्निबध्नाति कौन्तेय कर्मसङ्गेन देहिनं तमस्तु अज्ञानजं विद्धि मोहनं सर्वदेहिनां प्रमादालस्य निद्राभिर् तन्निबध्नाति भारत सत्त्वं सुखे संजयति रजकर्मणि भारत ज्ञानम् आवृत्य तु तमा प्रमादे संजयत्युदा रजस्तमज अभिभूय सत्त्वं भवति भारत रजसत्त्वं तमश्चैव तमसत्त्वं रजस्तदा सर्वदोषेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वमित्युदा लोभ प्रवृत्तिरारम्भ कर्मणामशमस्पृहा रजस्येतानि जायन्ते विवृद्धे परदर्शभा अप्रकाशो अप्रवृत्ति च प्रमादो मोह एव च तमस्येतानि जायन्ते विवृद्धे कुरु नन्दन यदा सत्त्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमाविदां लोकान् अमलान् प्रतिपद्यते यजसे प्रलयं गत्वा कर्मसङ्गिषु जायते तथा प्रलीनतमसि मूढयोनिषु जायते कर्मणा सुहृदस्याहु सात्विकं निर्मलं फलं रजस्तस्तु फलं दुःखम् अज्ञानं तमसः फलं सत्त्वा संजायते ज्ञानं रजसो लोभ एव च प्रमादमोहौ तमसो भवतो अज्ञानमेव च ऊर्ध्वं गच्छन्ति सत्त्वस्था मध्ये तिष्ठन्ति राजसाः जघन्या गुणवृत्तिस्था अधो गच्छन्ति तामसाः नान्यं गुणेभ्यः कर्तारं
यदा दृष्टानुपश्यति गुणेभ्यः च परं वेत्ति मद्भावं सोऽधिगच्छति गुणानि दानदित्यत्रीन् देहि देह समुद्भवान् जन्म मृत्यु जरा दुःखैर्विमुक्तो अमृतमश्नुते अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणान् एदानतीदो भवति प्रभो किं आचार्य कथं चैतान् स्त्रीन् गुणान् अधिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहम् एव च पाण्डव न दृष्टि सम्प्रवृत्तानि न निवृत्तानि काङ्क्षते उदासीनवत् आसीनो गुणर्यो न विचाल्यते गुणा वर्तन्त इत्येवं यो अवतिष्ठति न इङ्गते समदुःखसुखस्वस्था समलोष्टाश्मकाञ्चनः तुल्यप्रिया प्रियो धीरा तुल्यनिन्दात्मसंस्तुतिः मानापमानयोस्तुल्य तुल्यो मित्रादिपक्षयोः सर्वारम्भ परित्यागी गुणातीत स उच्यते मां च यो अव्यभिचारेण भक्तियोगेन सेवते सगुणान् समीत्येवान् ब्रह्म भूयाय कल्पते ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य अव्ययस्य च शाश्वतस्य च धर्मस्य सुखस्य ऐकान्तिकस्य च ॐ सत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रय विभागयोगो नाम चतुर्दशोऽध्यायः। हरे राम हरे राम राम हरे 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 राम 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 हरे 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 राम राम हरे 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 राम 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 हरे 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 राम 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 हरे हरे। Chapter 15, Jai Sri Kanan Mata Ji, please join. Jai Sri Kanan Mata Ji. Jai Sri Kanan Mata Ji. Hare Krishna, Hare Krishna. She was there right now. Mataji, start. Unmute, Mataji. Hare Krishna. Ah, yes. Mataji, unmute. Hare Krishna Mataji. Yes, yes, start, Mataji. Om Shri Paramatmane Namaha. Srimad Bhagavad Gita Atha Panchadashodhyayah Purushottama Yogaha Shri Bhagavanuvacha Urtvamulam Madashyagam Ashwattam Brahuravyayam Chandamsi Yasya Parnani Yestam Veda Saveda Ved Adashotvam Prashrudatasya Saga Guna Pravarta Vishaya Pravalaha Adasamulanyanusandadani Karmanubandini Manushya Loke Narubamasi Gatatobalapyade Nando Nachadir Nachacham Pradeshta Aswattamenam Suviruda Moolam Asanga Sastrena Drudena Chitva Tadat Padam Tat Parimargitavyam Yasmin Gadana Nivartandi Bhuyaha Tameva Chatyam Purusham Prabhatye Yada Pravarti Prashruda Purani Nirmana Moga Chita Sankatosha Adhyatma Nitya Vinivrata Kamaha
द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञैः गच्छन्त्यमूढा पदमव्ययं तत् न तत्पाशयते सूर्यो न च शाङ्खो न पावकः यत्कत्वा न निवर्तन्ते तत्ताम परमं मम ममैवांशो जीवलोके जीवभूत सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यत् अवाप्नोति यच्चाप्य उत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्कन्दान् इवाशयात् श्रोत्रं चक्षुषवर्षणं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयान् उपसेवते उत्क्रामन्दं स्थितं वापि पुण्यानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः यदातिथ्यकथं तेजो जगत्पाशयते किलं यच्चन्तरमसि यच्चाग्नौ तत्तेजो वित्ति मामहं कामाविश्य च भूतानि कारयामगमोजसा पुष्णामि सौषधी सर्वाः सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं च दोर्विदम् सर्वस्य साहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानममोघनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाकम् वापिमौ पुरुषलोके शरक्षाक्षर एव च शरः सर्वाणि भूतानि कूढस्थोचर उच्यते उत्तमः पुरुषस्त्वन्यः परमात्मेत्य उदाहृतः यो लोकत्रयमाविश्य पिबत्यव्यय ईश्वरः यस्मात् शरम् अधीतोऽहम् अक्षरात् अपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः यो माम् एवमसम्मूढो जानाति पुरुषोत्तमं स सर्वविद् भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद् बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्य च भारत ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे पुरुषोत्तमयोगो नाम पंचदशोऽध्यायः। हरे कृष्ण कृष्ण हरे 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 राम हरे राम राम हरे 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 राम हरे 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 राम हरे हरे राम राम हरे हरे राम राम हरे राम हरे राम हरे हरे राम हरे राम कृष्ण हरे राम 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 हरे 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 कृष्ण हरे कृष्ण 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 हरे कृष्ण राम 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 हरे हरे राम कृष्ण हरे हरे राम कृष्ण राम हरे राम राम हरे राम राम हरे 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 राम हरे राम Chapter 16 E Pramesh. E Pramesh. It's not there. Parameshwaram. E Pramesh. It's not. Chitra Mataji, can you recite Mataji? Chitra Mataji. Is she there? Okay. Chitra Mataji. Okay, I will start. Om Namo Bhagavate Vasudevaya. Om Namo Bhagavate Vasudevaya. Okay, I tried Mataji. You are not getting unmuted.
हरे कृष्णा माताजी। Yes, Mataji. Yes, Mataji. Start. ओम श्री परमात्मने नमः। अथ द्वादशोऽध्यायः दैवीमासिरिं सम्पद्विभाग योगः। श्री भगवान् उवाच अभयं सत्वशं शुद्धे ज्ञानं योग व्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधं त्यागक्षान्तिरुपैष्णं दया भूतेष्वलोलुप्त्वं मार्धं क्षीरचापलं तेजक्षमा धृतिशौचम् अद्रोहो नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भ्यो दर्पोऽभिमानश्च क्रोधः पारुष्वमेव च अज्ञानं चाभिजातस्य पार्थ सम्बलमाशुरीं दैवी सम्पत्तिः मोक्षाय निबन्धाय सुरीमता माशु च सम्पदं दैवीम् अभिजायतोऽसि पाण्डव द्वाभूतत्सर्गलोकेऽस्मिन् द्वैव आसुर एव च द्वौ दैवो विस्तरस्तश्च प्रोक्त आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठं ते जगदाहुरनीश्वरम् अपरस्परसम्भूतं किमन्यत् कामहैहुतम् एतां दृष्टि मम स्पष्टभ्य नष्टात्मानोत्पलबुद्धयः प्रवद्युत्कर्माणा क्षयाय जगतो हिताः कामम् आश्रित्य दुष्परं दम्भ्यमानमदान्विताः मोहधृतिर्वा सद्ग्राह्यं प्रवर्तन्तेषु चिव्रताः चिन्तामपि रिमेयां च प्रलयान्यामुपाश्रिताः कामोपभोग परमा एतावदित निश्चिताः आशापाशशतैर्बद्धाः कामक्रोध परायणाः इहन्ते कामभोगार्त्य मन्यायेन संजयान् इदमध्य मया लब्धिमं इमं प्रप्स्ये मनोरथम् इदमस्तीदमप्येम भविष्यति पुनर्धनम् असौ मया हतच्छत्रुर्निश्य चापरानपि ईश्वरो महं भोगी सिद्धोऽहं बलवान् सुखी आढ्योभिर्ज नवानस्मि क्रोध्यास्ति सदृशो मया यक्षे दास्यामि मोदिष्य विद्यज्ञानमि मोहिताः अनेक चित्त विभ्रांत मोहजाल समावृताः प्रसक्ता काम भोगेषु प्रतन्ति नरकेषु च आत्म संभाविता स्तब्धा धनमान मदान्विताः यजन्ते नाम यज्ञस्ते तम्भेना विधि पूर्वकम् अहंकारं बलं दर्पं कामं क्रोधं च संश्रिताः मामात्मपरे देहेषु प्रविद्यन्तोभ्य सूयकाः तानहं विद्विषत् क्रूरान् संसारेषु नराधमान् क्षिप्राभ्य श्रयत्स्माश्रुः आसुरमीष्वेव योनिषु आसुरीं योनिषु मापन्ना मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यधमां गतिं त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभान् स्मात्तेत्रम्यं त्यजेत् एतैर्विमुक्त कौन्तेय तमोद्वारैस्त्रिभिर्नरः
आचरध्यात्मनश्रेयस् ततो याति परां गतिं यत् शास्त्र विधि मृत्यु सिद्वर्तते काम कारतः न स सिद्धिमवाप्नोति न सुखं न परां गतिं तस्मात् शास्त्रं प्रमाणं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुम् अगरिषिः। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे चतुर्थोऽध्याय दशम श्री कृष्ण संवादे हरि ओम सर्वं श्री कृष्णार्पणमस्तु। हरे कृष्ण हरे हरे राम हरे राम हरे हरे राम हरे राम हरे हरे महालक्ष्मी महालक्ष्मी Chapter 17 B Mahalakshmi. हेलो हरे कृष्ण माता जी, अनम्यूट माता जी, अनम्यूट कीजिए। हरे कृष्ण माता जी। हरे कृष्ण माता जी। हरे कृष्ण, यू आर जॉइन जॉइन माता जी। हाँ, श्री okay, ओम श्री परमात्मने नमः। अथ सप्तदशोऽध्यायः श्रद्धात्रय विभाग योगः। अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्णा सत्त्वमाहो रजस्तमः। श्री भगवान् उवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूप सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषः यो यः श्रद्ध स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः। अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहंकार संयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान्। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तदा दानं तेषां वेदमिमं शृणु। आयुस्सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृदय आहारा सात्विकप्रियाः कट्वां लमणतृष्ट्यस्तीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्ट दुःखाशोकामयप्रदाः यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञः विधिदृष्णो ययुज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः। अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसं। विधिहीन समृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते। देवद्विजगुरुप्राज्ञा पूजनं शौचमार्जनं ब्रह्मचर्यमहिंसा च शरीरं तप उच्यते। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत्
स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनःप्रसादः सौम्यत्वं मौनमात्मन विनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते श्रद्धया परया तत्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवम् मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतं दातव्यमिति यद्दानं दीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतं यत्तु प्रत्युपकारार्थं फलमुद्दिश्य न पुनः दीयते च परिकृष्टं तद्दानं राजसंस्मृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतम् अवज्ञातं तत्तामसमुदाहृतम् ओम तत्सदिति निर्देशः ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिता पुरा तस्मादोमित्युदाहृत्य यज्ञदानतपक्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनं तदित्यनभिसन्धाय फलं यज्ञतपक्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्चब्दापार्थयुज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न च सत्प्रेत्य नो इहः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे श्रद्धात्रय विभाग योगो नाम सप्तदशोऽध्यायः कृष्णार्पणम् हरे कृष्ण हरे कृष्ण हरे हरे राम हरे राम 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 हरे राम हरे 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 कृष्ण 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 हरे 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 राम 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 हरे राम हरे राम हरे राम कृष्ण हरे कृष्ण हरे कृष्ण हरे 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 राम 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 Yes, chapter 18, Lakshmi Mataji. Unmute Mataji. Yes, you can start. Hare Krishna. हरे कृष्ण माताजी। ओम नमो भगवते वासुदेवाय। ओम श्री कृष्ण परमात्मने नमः। अथ अष्टादशोऽध्यायः मोक्ष संन्यास योगः। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशिनिषूदन। श्री भगवान् उवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणाः। त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपः कर्म न त्याज्यमिति चापरे। निश्चयं शृणु मे तत्र त्यागे भरतसत्तमा त्यागो विपुरुषव्याघ्र त्रिविधः सम्प्रकीर्तितः। यज्ञदान तपः कर्म न त्याज्यं कार्यमेव तत् यज्ञोदानं तपश्चैव पावनानि मनीषिणाम्। एतान्यपि तु कर्माणि संगं त्यक्त्वा फलानि च Na? Lakshmi Mataji.
हरे कृष्ण माता जी। हरे कृष्णा लक्ष्मी माता जी, नो वॉइस। ओम श्री परमात्मने नमः। अष्टादशोऽध्यायः। अर्जुन उवाच संन्यासस्य महाबाहो तत्त्वमिच्छामि वेदितुं त्यागस्य च ऋषिकेश पृथक् केशी निषूदन। श्रीभगवानुवाच काम्यानां कर्मणां न्यासं संन्यासं कवयो विदुः सर्वकर्मफलत्यागं प्राहुस्त्यागं विचक्षणः त्याज्यं दोषवदित्येके कर्म प्राहुर्मनीषिणः यज्ञदानतपकर्म न त्याज्यम् इति चापरे। निश्चयं शृणु मे तत्र त्यागे भरत सत्तम त्यागो हि पुरुष व्याघ्र त्रिविध संप्रकीर्तितः यज्ञदान तप कर्म न त्याज्यं कार्यमेव तत् यज्ञदानं तपश्चैव पावनानि मनीषिणाम् एतान्यपि तु कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतमुत्तमम्। यस्य तु संन्यासः कर्मणो नोपपद्यते मोहात् तस्य परित्यागः तामसः परिकीर्तितः दुःखम् इत्येव यत्कर्म कायक्लेश भयात् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव स त्याग सात्विको मतः न द्वेष्ट्या कुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः न हि देहभृतः शक्यं त्यक्तुं कर्मण्यशेषतः यस्तु कर्मफलत्यागी स त्यागीत्यभिधीयते अनिष्टम् इष्टं मिश्रं च त्रिविधं कर्मणः फलं भवत्यत्यागिनं प्रेत्य न तु सन्न्यासिनां क्वचित् पंचैतानि महाबाहो कारणानि निबोध मे सांख्ये कृतान्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता कारणं च पृथग्विधं विविधाश्च पृथक् चेष्टा दैवं चैवात्र पंचमम् शरीरवान् मनोभिर्यत् कर्म प्रारभते नरः न्यायं वा विपरीतं वा पंचैते तस्य हेतवः तत्रैवं सति कर्तारम् आत्मानं केवलं तु यः पश्यत्याकृतबुद्धित्वान् न स पश्यति दुर्मतिः यस्य नाहङ्कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि स इमा लोका न हन्ति न निबध्यते। ज्ञानं ज्ञेयं परिज्ञाता त्रिविधा कर्म चोदना कारणं कर्म कर्तेति त्रिविध कर्म संग्रहः ज्ञानं कर्म च कर्ता च त्रिधैव गुण भेदतः प्रोच्यते गुणसंख्याने यथावत् शृणुतान्यपि सर्वभूतेषु येनैकं भावम् अव्ययम् इक्षते अविभक्तं विभक्तेषु तज्ज्ञानं विद्धि सात्विकं पृथक्त्वेन तु यज्ञानं नानाभावान् पृथग्विधान् वेत्ति सर्वेषु भूतेषु तज्ज्ञानं विद्धि राजसम् यत्तु कृत्स्नवदे कस्मिन् कार्ये सक्तम् अहेतुकम् अत्वार्थ वदल्पं च तत्तामसम् उदारतं नियतं संगरहितम् अरागद्वेषतकृतम् अफलप्रेप्सुना कर्म यत्तत् सात्विकमुच्यते यत्तु कामेप्सु न कर्म अहङ्कारेण यवा पुनः क्रियते बहुलायासां तद्राजसमुदारतम् अनुबन्धं क्षयं हिंसा अनपेक्ष च पौरुषं मोहादारभ्यते कर्म यत्तत्तामसमुच्यते मुक्तसङ्गो नाहं वादी धृत्युत्साह समान्वितः सिद्ध्या सिद्धयोर्निर्विकारः कर्ता सात्विक उच्यते रागी कर्मफल प्रेप्सुर्लुब्धो हिंसात्मको शुचिः हर्ष शोकान्वितः कर्ता राजस परिकीर्तितः अयुक्त प्रकृत स्तब्धः सतो नैष्कृतिको लसः विषादी दीर्घसूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं धृतिश्चैव गुणतस्त्रिविधं शृणु प्रोच्यमानम् अशेषेण पृथक्त्वेन धनञ्जय प्रवृत्ति च निवृत्तिं च कार्याकारे भयाभये बन्धं मोक्षं च या वेत्ति बुद्धिः स पार्थ सात्विकी यया धर्मम् अधर्मं च कार्यं चाकार्यमेव च अयथावत् प्रजानाति बुद्धिः स पार्थ राजसी अधर्मं धर्म इति या मन्यते तमसावृता सर्वार्थान् विपरीतांश बुद्धिः स पार्थ तामसी धृत्या यया धारयते मन प्राणेन्द्रियक्रियाः योगेनाव्यभिचारिण्या धृतिः स पार्थ सात्विकी यया तु धर्मकामार्थान् धृत्या धारयते अर्जुन प्रसंगेन फलाकांक्षी धृतिः स पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदमेव च न विमुञ्चति दुर्मेधा धृतिः स पार्थ तामसी
सुखम इदानीं त्रिविधं शृणु मे भरतर्षभ अभ्यासधरमते यत्र दुःखान्तं च निगच्छति यत्तदग्रे विषमिव परिणामे मृतोपमं तत्सुखं सात्विकं प्रोक्तम् आत्मबुद्धि प्रसादजं विषयेन्द्रिय संयोगात् यत्तदग्रे मृतोपमं परिणामे विषमीव तत्सुखं राजसं स्मृतं यदग्रे चानुबन्धे च सुखं मोहनम् आत्मनः निद्रालस्य प्रमोदत्तं तत्तामसम् उदारतं न तदस्ति पृथिव्यां वा दिवि देवेषु वा पुनः सत्त्वं प्रकृतिजैर्मुक्तं यदेभिः स्यात् त्रिभिर्गुणैः ब्राह्मण क्षत्रिय विशा शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभाव प्रभवैर् गुणैः समोदमस्तप शौचं क्षान्तिरार्जवम् एव च ज्ञानं विज्ञानम् आस्तिक्यं ब्रह्म कर्म स्वभावजं शौर्यं तेजो धृतिर् दाक्ष्यम् उद्धे चाप्य पलायनं दानमीश्वर भवश्च क्षात्रं कर्म स्वभावजं कृषि गोरक्ष वाणिज्यं वैश्य कर्म स्वभावजं परिचर्यात्मकं कर्म शुद्धस्यापि स्वभावजं स्वे स्वे कर्मण्यभिरतः संसिद्धिं लभते नरः स्वकर्म निरत सिद्धिं यथा विन्दति तच्छृणु यथा प्रवृत्तिर्भूतानां येन सर्वमिदं ततं स्वकर्मणा तम् अभ्यर्च्य सिद्धिं विन्दति मानवः श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठिता स्वभाव नियतं कर्म कुर्वन्नाप्नोति किल्बिषं सहजं कर्म कौन्तेय सदोषम् अपि न त्यजेत् सर्वारम्भा हि दोषेण दुर्मेनाग्रे वाव्रतः असक्तबुद्धिर्सर्वत्र जितात्मा विगतस्पृहः नैष्कर्म्य सिद्धिं परमां संन्यासेनाधिगच्छति सिद्धिं प्राप्तो यथा ब्रह्म तथाप्नोति निबोध मे समासेनैव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्धया विशुद्धया युक्तो धृत्यात्मानं नियम्य च शब्दादीन् विषयान् त्यक्त्वा रागद्वेषो युद्धस्य च विविक्त सेवी लघ्वासी यत वा कायमानसः ध्यान योग पर नित्यं वैराग्यं समुपश्रिताः अहङ्कारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निर्ममः शान्तो ब्रह्मभूयाय कल्पते ब्रह्मभूत प्रसन्नात्मा न शोचति न कांक्षति सम सर्वेषु भूतेषु मद्भक्तिं लभते पराम् भक्त्या माम् अभिजानाति यावान् यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तद् अनन्तरं सर्वकर्माण्यपि सदा कुर्वणो मद्व्यपाश्रयः मत्प्रसादादवाप्नोति शाश्वतं पदम् अव्ययं चेतसा सर्वकर्माणि मयि सन्न्यस्य मत्परः बुद्धियोगम् उपाश्रित्य मच्चित्तः सततं भव मच्चित्तः सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेतत्वम् अहङ्कारान् न शोषसि विनङ्क्षसि यद् अहङ्कारम् आश्रित्य न योत्स्य इति मन्यसे मिथ्यै स व्यवसायस्ते प्रकृतिस्त्वां नियोक्ष्यति स्वभावजेन कौन्तेय निबद्ध स्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्वसोऽपि तत् ईश्वर सर्वभूतानां हृद्देशे अर्जुन तिष्ठति ब्राह्मयन् सर्वभूतानि यन्त्रारूढानि मायया तमेव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परां शान्तिं स्थानं प्राप्स्यसि शाश्वतम् इति ते ज्ञानम् आख्यातं गुह्यात् गुह्यतरं मया विमृश्ये तदशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूयः शृणु मे परमं वचः इष्टोऽसि मे दृढम् इति ततो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु माम् एवैष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यः मोक्षयिष्यामि मासुचः इदं तेना तपस्काय न भक्ताय कदाचन न चाशुश्रूषवे वाच्यं न च मां योऽभ्यासूयति या इदं परमं गुह्यं मद्भक्तेष्वभिधास्यति भक्तिं मयि परां कृत्वा माम् एवैष्यत्या संशयः न च तस्मान् मनुष्येषु कश्चिन्मे प्रिय कृत्तमः भविता न च मे तस्मात् अन्य प्रियतरो भुवि अध्येष्यते च य इमं धर्म्यं संवादम् आवयोः ज्ञानयज्ञेन तेनाहम् इष्टस्याम् इति मे मतिः श्रद्धावान् अनुसूयाश्च शृणुयाद् अपि यो नरः सोऽपि मुक्तः शुभालोकान् प्राप्नुयात् पुण्यकर्मणाम् कच्चिदेतत् श्रुतं पार्थ त्वयैकाग्रेण चेतसा कच्चित् अज्ञानसम्मोह प्रणस्तस्ते धनञ्जय अर्जुन उवाच नस्तो मोह स्मृतिर्लब्धा त्वत्प्रसादान्
मयाच्युत स्थितोऽस्मि गतसंदेहः करिष्ये वचनं तव। संजय उवाच इत्यहं वासुदेवस्य पार्थस्य च महात्मनः संवादम् इमम् अश्रौषम् अद्भुतं रोमहर्षणं व्यासप्रसादात् श्रुतवान् एतद् गुह्यमहं परं योगेश्वरात् कृत्स्नात् साक्षात् कथयतः स्वयं। राजन् संश्रुत संवादमिमम् अद्भुतं केशवार्जुनयोः पुण्यं ऋषयामि च मुहुर्मुहुः तच्च संश्रुत्य रूपम् अत्यद्भुतं हरेः विस्मयो मे महान् राजन् ऋषयामि च पुनः पुनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र शरीरविजयो भूतिर् ध्रुवनीतिर्मतिर्ममः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे मोक्षसंन्यासयोगो नाम अष्टादशोऽध्यायः। हरे कृष्णा हरे कृष्णा हरे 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 राम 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 हरे हरे कृष्ण हरे राम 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 हरे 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 कृष्ण हरे राम हरे हरे राम कृष्णा राम कृष्णा हरे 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 राम कृष्णा हरे कृष्णा कृष्णा हरे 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 राम हरे राम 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 हरे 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 राम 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 हरे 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 All राम हरे राम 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 हरे हरे to all the हरे devotees. राम राम हरे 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 राम हरे हरे राम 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 हरे राम राम हरे राम हरे। सभी को हरे कृष्णा। सब डिवोटीज ने बहुत अच्छा रेसिटेशन किया है। जिनको भी भाग लेना है अगले एकादशी को, those who want to take participate in Ekadashi recitation, please give their names to Janvi Shri Mataji and Devika Shetty Mataji. They are in charge of it. And I am thankful to all those who are taken more pains for giving us this recitation, for giving us this seva. And even I would like to call our Prabhuji, Namanishta Das Prabhuji, who can shower his blessings on us. May he bless us. So I request Prabhuji to join us if he can. Hare Krishna, Prabhuji, will you please join? Hare Krishna, Prabhuji, Namanishta Prabhuji, will you please join Prabhuji for few seconds? Hare Krishna, Prabhuji. Prabhuji, I request you to join for few seconds to bless all of us on this Ekadashi day. If you can, Prabhuji, please. We are eagerly waiting. Prabhuji is busy, it seems. Hare Krishna, everyone. We are trying that let Prabhuji bless us. We are waiting for that. Yes, Mataji, those who जिनको भी आपको रेसिटेशन करनी है वो आप जानवी माताजी, देविका माताजी को और उनका जो लिंक आता है मिंगलुरु पे, उनको आप संपर्क करें so that वो आपको चांस देंगे अगले एकादशी को।
तो we want more reciters on एकादशी डे। तो जो नए हैं वो उनको अगर आप भाग लेना चाहते हैं तो उनको आप नाम दें। they will choose you, they will give you the chance, sure. I think Prabhuji is busy. I'm not getting the slide. Okay, we'll wait for a few seconds if we can, otherwise we'll stop here. सभी ने अच्छा किया है। All will get blessed by the Lord, Supreme Lord, and we are very thankful to it. Even the Chitra Mataji and also Nirguna Mataji had shared screen, and we are also thankful for the seva. All the Prabhujis and Matajis who have taken part in this also, we are great thankful to you, and also to the ISKCON Mangaluru. विद्या कामत माता जी, आप मंगलुरु के इसमें अभी जो एकादशी का ये निकलता है, जो लिंक आता है उसके ऊपर आपको सब ये आएगा कि कभी कभी रेसिटेशन रहता है। तो अदरवाइज मैं जानवी माता जी को बोलती हूँ कि हाउ टू गेट कॉन्टेक्ट to you or how to send the link, नहीं तो वो उनका नंबर आपको भेजेंगे, so you can ask her. But there is जब भी एकादशी के पहले 8-15 दिन पहले ही आता है कि जिनको भी भाग लेना है तो यस माता जी, आपको क्या बोलना है, पूछना है? If anybody having doubts can ask. If anybody is having doubts regarding anything, so you can. हरे कृष्णा माता जी, धन्यवाद प्रणाम। हरे कृष्णा माता, हरे कृष्णा माता जी। क्या हम सब लोग एक बार 18.78 श्लोक का 3 बार रिसाइट करेंगे जब तक तक? हाँ, कौन सा? 18.78 लास्ट वन। ओके, श्योर। माता जी, थैंक यू। यत्र योगेश्वर कृष्ण श्री विजय कृष्ण यत्र पार्थो धनुर्धरः तत्र श्री विजयो भूतिर्मतिर्ममः। कृष्ण यत्र पार्थो धनुर्धरः तत्र श्री विजयो भूतिर्मतिर्मति। ओके, अभी हम लोग सब 3 times हरे कृष्णा बोलेंगे एंड देन विल स्टॉप हियर। मैं अनम्यूट करती हूँ सभी को, 3 बार हरे कृष्णा बोल के विल स्टॉप। ओके, हरे कृष्णा हरे कृष्णा हरे कृष्णा हरे राम हरे राम हरे राम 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 हरे हरे राम हरे राम राम हरे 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 राम राम हरे हरे Everyone, thank you very much. राम राम हरे हरे श्री कृष्ण हरे कृष्ण हरे राम। माता जी, थैंक यू हरे कृष्ण। हरे राम राम हरे हरे। माता जी।